ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। निरुक्तम् प्रथमाध्यायः पंचमः पादः। निरुक्त प्रथम अध्याय पंचम पाद। इदानीम् अवसरः वर्तते अध्यापनस्य। आज का जो पाठ है, इस पाठ में निरुक्त का प्रयोजन क्या है, निरुक्त शास्त्रस्य किं प्रयोजनम्। सन्ति बहूनि शास्त्राणि येषाम् अध्ययनम् अस्माभिः क्रियते। एतेषु बहुषु शास्त्रेषु निरुक्तशास्त्रस्य किं प्रयोजनम्, कथं तत्र निरुक्तम् अध्येयम्, निरुक्ताध्ययनस्य किं प्रयोजनम्, अस्ति किञ्चित् वैशिष्ट्यम् अथवा शास्त्रम् अस्ति इति तस्मात् अध्येयम्। एतादृशाः केचन प्रश्नाः भवन्ति यत् निरुक्तशास्त्रस्य किं प्रयोजनम्। अथापि इदमन्तरेण मन्त्रेष्वर्थप्रत्ययो न विद्यते, अर्थमप्रतीयतो नात्यन्तं स्वरसंस्कारोद्देशः। तदिदं विद्यास्थानं व्याकरणस्य कार्त्स्न्यं स्वार्थसाधकं च। ये कह रहा है, अथापि इदमन्तरेण, अथ अधिकारार्थकः अयम् अथ शब्दः। इदमन्तरेण, इदं निरुक्तशास्त्रं विना मंत्रेषु अर्थ प्रत्ययः, मंत्रेषु अर्थज्ञानं प्रत्ययः, ज्ञानं प्रतीयते विधीयते इति प्रत्ययः, प्रत्ययः अर्थात ज्ञानं, मंत्रेषु अर्थज्ञानं न भवति, न विद्यते। निरुक्त के बिना मंत्र का अर्थ नहीं हो सकता, नहीं हो सकता। पुनश्च अर्थम अप्रतीयतः नात्यंतं स्वर संस्कारोद्देशः। कद जहाँ अर्थम न जानाति स खलु सम्यक्तया स्वरस्य संस्कारस्य च व्याकरणस्य प्रक्रियायाः च ज्ञानं कर्तुं न शक्नोति। जो अर्थ नहीं जानेगा तो उसे स्वर मन उदात्तादयः स्वरः, उदात्तादि स्वरः, उदात्त आदि स्वर और संस्कार, व्याकरण का प्रकृति और प्रत्यय, इसका ज्ञान नहीं हो सकता। तदिदं विद्यास्थानं व्याकरणस्य कार्त्स्न्यं स्वार्थ साधकं च। यह कहता है, इदम निरुक्त शास्त्रम विद्यास्थानम, चतुर्दश विद्याया स्थानम विद्यते, तथा च व्याकरणस्य व्याक्रियन्ते व्युत्पाद्यन्ते शब्दः अनेन इति व्याकरणं यद वेदांगम अस्ति तस्य व्याकरणस्य कार्त्स्न्यं मनपूरकं। कार्त्स्न्यं तो केवलं किं व्याकरण शास्त्रम एव पूरयति। अयमत्र विशेषः यत् निरुक्त शास्त्रम व्याकरणस्य पूरकं शास्त्रमस्ति। यावत् निरुक्तं नाधीते तावत् व्याकरणस्य सम्यक् ज्ञानं न भवति। व्याकरणस्य कार्त्स्न्यं कृत्स्नता अर्थात पूर्णता, इससे व्याकरण पूर्ण होता है। व्याकरण से निरुक्त व्याकरणस्य कार्त्स्न्यं वर्तते,
इदं निरुक्तशास्त्रं। तर्हि प्रश्नः भवति, यत् केवलं व्याकरणस्य उपकाराय निरुक्तम् अध्येतव्यम्, अध्ययनं कर्तव्यं, निरुक्तस्य पठनं विधेयं, यत् केवलं व्याकरणस्य उपकाराय एव इदं शास्त्रं प्रवृत्तम्? क्या यह व्याकरण का पूरक शास्त्र है? केवल व्याकरण को पूर्ण करने के लिए यह शास्त्र प्रवृत्त हुआ है? कहते स्वार्थ साधकम च, न केवलम व्याकरणम एव पूरयति अपितु स्वार्थम अपि साधयति, नैजम कार्यम अपि करोति। नैजम कार्यम किं वर्तते? निर्वचनम। निर्वचनम सर्वथा इदं ध्यातव्यं वर्तते, यद् व्युत्पत्ति ही या व्याकरणेन क्रियते, तो व्युत्पत्ति ही निर्वचनम च द्वौ पृथक भूतौ स्तः, द्वौ पदार्थौ भवतः। व्युत्पत्ति व्याकरणेन, निर्वचनम निरुक्तेन। न केवलेन निरुक्तेन, यतो हि व्युत्पत्तौ किं भवति? एकेन धातुना सह कश्चन नियतः प्रत्ययः विधीयते, तेन तस्य व्युत्पत्तिर्भवति, तेन तस्य अर्थज्ञानं क्रियते। परंतु निर्वचने विशिष्टम् इदम् अस्ति यत् अनेके धातवः तत्र उपदिश्यन्ते। अर्थात अस्य शब्दस्य ये संभाविताः अर्थाः विद्यन्ते, तेषां सर्वेषाम् अर्थानां सिद्ध्यर्थम् अनेके धातवः प्रत्ययाश्च उपदिश्यन्ते। अर्थात शब्दस्य एकैव कश्चित् अर्थः नियतः अर्थः भवेत्, तथा नास्ति, अपितु तो मल्टीपर्पस यूज, अर्थात वेद मंत्रस्य प्रयोजनानि बहूनि सन्ति। वेद मंत्रस्य अनेके अर्थाः विद्यन्ते। यथा मृत्तिका भवति, मृत्तिकायाः निर्माणं मूर्ति निर्माणम् अथवा किमपि निर्मातुं शक्यते। तद्वदेव भगवतो वेदस्य देशकालावरोधेन प्रयोजनानुरोधेन विनियोगो भवति। यो हि विनियोग विशिष्टं जानाति स एव विनियोगं कर्तुं शक्नोति। तस्मात् स्वार्थ साधकं च न केवलं व्याकरणम एव उपकरोति, न केवल यह शास्त्र व्याकरण का उपकारक है, वेदार्थ ज्ञान भी इससे होता है। तस्मात् स्वार्थ साधकम च यह कहा गया। अब जब इसने कहा जब हम मंत्र का अर्थ करेंगे, निरुक्त के बिना मंत्र का अर्थ नहीं हो सकता, एक नया पक्ष आया। यदि मंत्रार्थ प्रत्यय अनर्थकम भवतीति कौत्सः अनर्थका ही मंत्राः। मंत्रार्थ प्रत्ययाय यदि मंत्रः निरुक्त शास्त्रम इदम निरुक्त शास्त्रम अर्थज्ञानाय एव वर्तते। यदि अस्माकं विश्वासः भवति यत् निरुक्त शास्त्रम विना अर्थज्ञानं वेदार्थं न जानाति कश्चित्, तर्हि यदि चेत् तदेव सत्यं, तर्हि अनर्थकं भवतीति कौत्सः। कौत्सा च कुत्सस्य अपत्यं पुमान् कौत्सः कश्चित् आचार्य विशेषः कश्चित् ऋषिः असौ ब्रूते अनर्थकं भवतीति कौत्स अनर्थका हि मंत्राः। ये केचन मंत्राः अग्निमीले पुरोहितम् इखे तोर्जेत्वा वायवस्थः षण्णो देवीरविष्टय अग्न आयाहि बीतये। एतासु संहितासु ये मंत्राः पठिताः ते सर्वेपि मंत्राः अनर्थकाः सन्ति। ते यतो हि अस्माकं वैदिकाः गुरुकुले किं कुर्वन्ति? मंत्रस्य स्वरपूर्वकं स्वाध्यायं कुर्वन्ति।
न तत्र अर्थज्ञानस्य प्रयोजनं दृश्यते। अनुष्ठाने पूजापाठे कर्मकाण्डे सर्वत्र तु मन्त्रमात्रस्य मूलमात्रस्य एव पाठः श्रूयते। तस्मात् मंत्राः अनर्थकाः। अयं प्रश्नः यह प्रश्न होगा छात्रों के लिए, मंत्रः सार्थकः अनर्थको वा? मंत्र सार्थक है या अनर्थक है? केन उक्तं मंत्रः अनर्थकः? कौत्सः, कौत्स नामकः आचार्यः ब्रूते यत् मंत्रः अनर्थकः वर्तते। यदि मंत्रः अनर्थकः तर्हि निरुक्तशास्त्रस्य प्रयोजनं शून्यं। यतो हि अर्थज्ञानाय प्रवृत्तम् इदं शास्त्रं नास्ति अस्य प्रयोजनं, यतो हि मंत्रः अनर्थकः भवति। मंत्र अनर्थक है तो फिर आपने कहा जो हम इसमें वेद का जो मंत्र का जो अर्थ है उसे कहेंगे